मित्राणि नमस्कारः। मणिका संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयं सप्तमम् अभ्यासं पठामः। एतस्य अभ्यासस्य प्रथमः भागः आरभ्यते। अस्मिन् अभ्यासे वयं भूतकालः अथवा लङ्लकारः इति विषयं पठिष्यामः। षष्ठे अभ्यासे वयं वर्तमानकालस्य विषये पठितवन्तः। स्मरन्ति वा? वर्तमानकालः कः भवति? आम्, उत्तमम्। प्रारब्धः अपरिसमाप्तः च यः कालः भवति सः वर्तमानकालः भवति। यथा सीता नृत्यति, कोकिलः गायति। एतयोः वाक्ययोः नृत्यति, गायति इत्यत्र कः लकारः अस्ति? सम्यक्, अत्र लट्लकारः अस्ति। अर्थात् वर्तमानकालस्य कृते लट्लकारस्य प्रयोगं कुर्मः। अधुना वयं भूतकालं विचारयामः। किं भवन्तः जानन्ति यत् भूतकालस्य कृते कस्य लकारस्य प्रयोगः भवति? समीचीनम्, लङ्लकारस्य प्रयोगः भवति। अस्तु, तर्हि लङ्लकारस्य प्रयोगः कदा कर्तव्यः, कथं च कर्तव्यः इति पश्यामः। लङ्लकारविषये एतत् वाक्यं सर्वदा स्मरन्तु। यत् कार्यम् अद्यतनात् पूर्वं भूतं तत्र लङ् भवति। न अद्यतनम् अनद्यतनं भवति। अर्थात् यत् कार्यम् अद्य न भवति अपितु अद्यतनात् पूर्वं भवति तत् अनद्यतनं भवति। तत्र लङ्लकारस्य प्रयोगं कुर्मः। यस्मिन् दिने वयं स्मः तत् दिनम् अद्यतनदिनं भवति। यथा चिन्तयन्तु, अद्य रविवासरः अस्ति। तर्हि अद्यतनं दिनं किमस्ति? उत्तमम्, अद्यतनं दिनं रविवासरः अस्ति। यदि अद्यतनं दिनं रविवासरः तर्हि पूर्वतनं दिनं किम्? साधु साधु, शनिवासरः इति पूर्वतनं दिनं भवति। अत्र एकः विषयः स्मर्तव्यः। अद्यतनात् पूर्वं शनिवासरः अपि भवति, शुक्रवासरः अपि भवितुम् अर्हति, अथवा गुरुवासरः अपि भवितुम् अर्हति, अथवा अद्यतनात् पूर्वम् एकः सप्ताहः अपि भवितुम् अर्हति, एकः मासः, एकं वर्षम्, अथवा ततः अपि अधिकानि वर्षाणि भवितुम् अर्हन्ति। अतः यत् कार्यम् अद्यतनात् दिनात् पूर्वं जातं भवति तत्र वयं लङ्लकारस्य प्रयोगं कुर्मः। अधुना अधोलिखितानि वाक्यानि ध्यानेन पठन्तु। नलः राजा आसीत्। बालकः ह्यः मातुलगृहम् अगच्छत्। अहम् एकदा वने चरन् अपश्यम्। अधुना वदन्तु, एतेषु वाक्येषु क्रिया कदा जाता अस्ति? अर्थात् क्रिया अद्य जाता अस्ति वा अथवा अद्यतनात् दिनात् पूर्वं जाता अस्ति? अथवा अद्यतनात् दिनात् श्वः अथवा परश्वः जाता अस्ति? अस्तु, क्रिया कदा जाता अस्ति इति ज्ञातुम् एकैकं वाक्यं परिशीलयामः। तत्र प्रथमं वाक्यं नलः राजा आसीत्। अस्मिन् वाक्ये क्रियापदं किमस्ति? आसीत् इति क्रियापदम् अस्ति। नलः कश्चन राजा आसीत्। सः बहोः कालात् पूर्वं जातः। नलः अद्यतनात् दिनात् पूर्वं जातः। अतः वयं लङ्लकारस्य प्रयोगं कुर्मः। आसीत् इति पदं कस्मिन् लकारे भवति?
समीचीनं लङ्लकारे भवति। अत्र कः धातुः अस्ति? अत्र अस् इति धातुः अस्ति। अत्र कः पुरुषः किञ्चवचनम्? आसीत् इत्यत्र प्रथमपुरुषः एकवचनं च अस्ति। अधुना द्वितीयं वाक्यं पश्यामः। बालकः ह्यः मातुलगृहम् अगच्छत्। अत्र अगच्छत् इति क्रियापदम् अस्ति। बालकः मातुलगृहं कदा अगच्छत्? ह्यः अगच्छत्। ह्यः अर्थात् अद्यतनात् पूर्वतनीयं दिनम्। बीता हुआ कल। तेन स्पष्टम् अस्ति यत् बालकः अद्यतनात् दिनात् पूर्वतने दिने मातुलगृहम् अगच्छत्। अतः अगच्छत् इत्यत्र लङ्लकारस्य प्रयोगं कुर्मः। अगच्छत् इत्यत्र कः लकारः, कः पुरुषः, किञ्चवचनम्? आम्, समीचीनम्। अगच्छत् इति रूपं लङ्लकारे भवति। अत्र प्रथमपुरुषस्य एकवचनं भवति। इदानीं तृतीयं वाक्यं पश्यामः। अहम् एकदा वने चरन् अपश्यम्। अत्र क्रियापदम् अपश्यम् इति अस्ति। अपश्यम् अर्थात् अहं दृष्टवान्, मैंने देखा। अत्र क्रिया अद्यतनात् दिनात् पूर्वं जाता अस्ति। अतः लङ्लकारस्य प्रयोगं कुर्मः। अपश्यम् इति लङ्लकारे प्रथमपुरुषस्य एकवचनं भवति। तर्हि एतावता सामान्यतया भूतकालाय लङ्लकारस्य प्रयोगः भवति इति वयं ज्ञातवन्तः। एतावता सप्तमस्य अभ्यासस्य प्रथमः भागः समाप्तः भवति। मिलामः अग्रिमे भागे। धन्यवादः।